अस्य श्रीशाकम्भरी कवचस्य स्कन्दर्षिः शाकम्भरी देवता अनुष्टुप् छन्दः चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः ध्यानम् शूलं खड्गं च डमरुं दधानाम भयप्रदम् सिंहासनस्थां ध्यायामि देवी शाकम्भरीमहम् अथ कवचम् शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णोरमे नन्दजः पातु नासिकां पातु पार्वती ओष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखम् महासरस्वती जिह्वां चामुण्डावतु मे रदाम् कालकण्ठसती कण्ठं भद्रकाली करद्वयम् हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मेऽवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगीशा पातु मे कटिम् ऊरु